श्रूयते किल? महोदय। आरम्भं कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। सर्वेषां नमस्कारः। संक्षेप रामायण वर्गे सर्वेषां स्वागतम्। वर्गस्य अस्य चालकः अस्ति श्रीमान् रामचन्द्र महोदयः, डॉक्टर रामचन्द्र महोदयः। महोदयं प्रार्थये यत् वर्गस्य आरम्भं करोतु इति। ततः पूर्वं वयं श्लोकानां 10 श्लोकानां पारायणं कुर्मः। यः पिबन् सततं रामचरितामृतसागरम्, अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम्। आर्तानामार्तिहन्तारम्, भीतानां भीतिनाशनम्, द्विषतां कालदण्डं तं रामचन्द्रं नमाम्यहम्। तमः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान्, पीनवक्षा विशालाक्षो लक्ष्मीवान् शुभलक्षणः। धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः, यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान्। प्रजापतिसमः श्रीमान् धाता रिपुनिषूदनः, रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता। रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता। वेदांगतत्त्वज्ञो धनुर्वेदे च निष्ठितः, सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान्। सर्वलोकप्रियः साधुः अदीनात्मा विचक्षणः, सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः। आर्यः सर्वसमश्चैव सदैकप्रियदर्शनः, स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः। समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव, विष्णुना सदृशो वीर्ये सोमवत् प्रियदर्शनः। कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः, धनदेन समस्त्यागे सत्ये धर्म इवापरः। तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं, ज्येष्ठं श्रेष्ठगुणैर्युक्तं
प्रियं दशरथः सुतं प्रकृतीनां हितैर्युक्तं प्रकृति प्रियकाम्यया। तपस्विनं वाल्मीकिं अवतार पुरुषं श्रीरामं च नत्वा अद्यतन संक्षेप रामायण वर्गस्य प्रारंभं कुर्मः। नमः सर्वेभ्यः। गतवर्गेषु वयं दृष्टवन्तः यत् तपस्वी वाल्मीकिः नारदं मुनिं पृष्ठवान् प्रश्नान्। धर्मज्ञः सत्यसन्धः इत्यादि गुणोपेतः कः अस्ति इदानीन्तन लोके, तत् ज्ञातुं मम जिज्ञासा अस्ति। कुतूहलोऽस्मि, ज्ञातुकामोऽस्मि। भवानेव मम प्रश्नस्य अथवा कुतूहलस्य निवारणं कर्तुं समर्थः अस्ति। अतः कृपया सर्वगुणोपेतः कः इति भवान् निवेदयतु इति सम्प्रार्थितवान् वाल्मीकिः नारद महर्षिं। तदा नारदः महर्षि आरंभे एव तादृश गुणोपेतः कः, इक्ष्वाकुकुल संपन्नः श्रीरामः एव अत्यंत विख्यातः प्रसिद्धः, सर्वे जानन्ति, जनैः श्रुतः इति उक्तवान्। तस्य गुणाः के इति गुणानां वर्णनस्य आरम्भं कृतवान् अस्ति। तत्र अन्तिमे वयं दृष्टवन्तः सुविक्रमः इति एकः गुणः, तदनन्तरमेव समः समविभक्ताङ्गः इति आगच्छति। सुविक्रमः इति गुणस्य अर्थः कः इति वयं दृष्टवन्तः। गतिशीलः इति। तत्र सिंहगतिः, ऋषभगतिः, गजगतिः, व्याघ्रगतिः इति गतयः, विभिन्नाः गतयः सन्ति इति व्याख्याने उक्तमस्ति। तादृश चलने सौन्दर्यम् अस्ति तस्य श्रीरामस्य। अन्यः अर्थः अस्ति गतिः इति शब्दस्य। रामस्य अयनं रामायणम् इति वदामः। तत्र अयनम् इति शब्दस्य गतिः इत्यर्थः अस्ति। नाम रामस्य जीवनशैली या अस्ति सा इत्यर्थः। तदेव कंबरामायणे उक्तमस्ति, नडयिन् निन्नु उयर् नायकन् इति। नडै नाम अत्र गतिः इत्यपि अर्थः, जीवनशैली इत्यपि अर्थः। रामस्य
एकैकस्य अंशस्य परिशीलनं यदा कुर्मः सः अत्यंत शीलवान् सुशीलः सः इति ज्ञायते, सुशीलगुणसम्पन्नः सः इति ज्ञायते। अतः एव सुविक्रमः इति दृष्टवन्तः। इदानीम् अग्रिम गुणाः के इति क्रमशः वयं परिशीलयामः। समः, समविभक्ताङ्गः, स्निग्धवर्णः, प्रतापवान्, पीनवक्षा, विशालाक्षः, पीनवक्षाः विशालाक्षः, लक्ष्मीवान् शुभलक्षणः इति अस्मिन् श्लोके विविध गुणाः उल्लिखिताः। प्रथमं समः इति। अत्र समः नाम तस्य शरीर अवयवेषु विद्यमान अवयवाः सर्वे न अतिदीर्घः न अतिह्रस्वः, लक्षणानुसारम् अस्ति, सन्ति अवयवाः इति। अतः समः व्याख्यानकर्ता एवं उल्लेखः कृतः, षण्णवत्यङ्गुल उच्छ्रायः सार्वभौमो भवेन् नृपः इति लक्षणम् उक्तमस्ति। भौमः नृपः, नृपः सः राजा एव, किन्तु सः सार्वभौमः भवति इति कथं ज्ञायते? तस्य शरीर समत्वेन ज्ञायते। तस्य उच्छ्रायः नाम औन्नत्यम् इत्यर्थः। षण्णवत्यङ्गुलो अंगुल उच्छ्रायः, षण्णवत्यङ्गुलम् इति यदस्ति आधुनिककाले यदा पश्यामः, परिचित संख्यया पश्यामः, 8 फीट इति वदामः। षण्णवत्यङ्गुलम् इति यदस्ति परिमाणं तद् किम्? 8 फीट। अतः रामस्य औन्नत्यं कियत् आसीत् इति पश्यामः, 8 फीट। तादृशः सः। तादृशः यदि भवति एकः नृपः, सः निश्चयेन सार्वभौमः भवति इति लक्षणं वदति इति उल्लेखः कृतः व्याख्यानकर्त्रा। अतः तादृशः रामः। पूर्वं प्रत्येकम् अंगस्य वर्णनं कृतम्। अतः आहत्य यदा अस्य शरीरं पश्यामः, औन्नत्यं पश्यामः, तत् समत्वम् अस्ति, समः इति। इदानीम् अग्रिम गुणः अस्ति समविभक्ताङ्गः। समः इति आहत्य स्वरूपम्। इदानीं समविभक्ताङ्गः इति यदा पश्यामः, प्रत्येकम् अङ्गं कीदृशम् आसीत्? सम्यक् विभजितम् आसीत्। न्यूनमपि नास्ति, अधिकमपि नास्ति। एवं लक्षणानुसारं विभक्तम्। समानी विभक्तानि नाम तत्र अवयवानि, तस्य परिमाणानि समतया विभक्तानि। यस्य
अवयवाः करचरणादि अवयवाः एव अंगानि अंगभूतानि सन्ति। तादृश अंगभूतानि अष्टिष्टानि सन्ति। पृथक् पृथक् पार्थक्येन यदा पश्यामः प्रत्येकम् अंगं पश्यामः तत् सम्यक् विभजितम् अस्ति। समविभक्ताङ्गः। सामान्यं वयं मनुष्याणां शरीरं पश्यामः, अवयवान् पश्यामः। कस्यचित् नासिका दीर्घा भवति, कस्यचित् नेत्रं बहु बृहत् भवति, कस्यचित् कर्णः लघुकर्णः भवति अथवा दीर्घकर्णः भवति। एवम् एकैकम् अङ्गं यदि पश्यामः तत्र दीर्घत्वं भवति अथवा ह्रस्वत्वं भवति। कदाचित् सर्वेषाम् इति न, एकैकस्य किञ्चित् भवितुम् अर्हता अस्ति। किन्तु श्रीरामं यदा पश्यामः तस्य एकम् एकम् अवयवमपि यथा लक्षणम् अस्ति, सामुद्रिका लक्षणे यथा उक्तमस्ति तादृशम् अस्ति। अतः समविभक्ताङ्गः। तत्र सामुद्रिकायाम् उक्तमस्ति भ्रुवौ नासापुटे नेत्रे कर्णौ ओष्ठौ च चूचुकौ कूर्परौ मणिबन्धौ च जानुनी वृषणौ कटी करौ पादौ स्थिचौ यस्य समौज्ञेयः स भूपतिः। एवं अवयवानां नामानि उक्त्वा यस्य समौ ज्ञेयः, समत्वम् अस्ति सर्वत्र। इदानीं कर्णद्वयम् अस्ति, एककर्णः दीर्घः अस्ति, अन्यकर्णः न्यूनः अस्ति। एतादृशभेदः नास्ति, सर्वं समानं, तस्य परिमाणः समानः अस्ति। तादृशं समत्वम् अस्ति, सः भूपतिः भवति। एकः मनुष्यः सः राजा भवति, भूपतिः भवति। अग्रिम गुणः अस्ति स्निग्धवर्णः। तस्य शरीरवर्णः कथम् अस्ति? स्निग्धवर्णः। स्निग्ध, स्निग्धः नाम स्नेहयुक्तः इत्यर्थः। तमिळ् भाषायां पलपलप्पु इति वदामः, शैनिङ्ग् इति वदामः। तदेव अत्र स्निग्ध इति पदेन सूच्यते। फालफल्यम् अस्ति स्निग्धवर्णः। यस्य वर्णः, शरीरवर्णः स्निग्धः अस्ति सः स्निग्धवर्णः। तत् स्निग्धत्वं किं बोधयति इति व्याख्यानकर्त्रा एकः श्लोकः प्रदर्शितः अस्ति। नेत्रस्नेहेन सौभाग्यम्। यदि नेत्रद्वये स्निग्धत्वम् अस्ति तद् किं बोधयति? तस्य सौभाग्यं, सौभाग्यवान् अस्ति सः इति सूचयति। दन्तस्नेहेन भोजनम्। दन्तेषु स्निग्धत्वम् अस्ति, तद् किं बोधयति? सः भाग्यशाली अस्ति, सर्वथा सः भोजनं प्राप्नोति इति। त्वचस्नेहेन शय्या च। यदि त्वचा स्नेहत्वम् अस्ति तत्र सः शान्ततया निद्रां करोति। शय्या नाम अत्र निद्रा। पादस्नेहेन वाहनम्। पादस्नेहेन, पादेषु यदि पादद्वये यदि स्निग्धत्वम् अस्ति तद् वाहनप्राप्तिः अस्ति इत्यर्थः।
इति एकैक अंगे विशिष्ट अंगेषु स्निग्धत्वमस्ति तस्य फलं किम् इति उक्तमिति व्याख्यानकर्त्रा उल्लेखः कृतः। एवं अत्यंत स्निग्धवर्णयुक्तः सः श्रीरामः इति। अनन्तरमस्ति प्रतापवान्, तेजस्वी इति अर्थः अस्ति। श्रवणमात्रेण शत्रुहृदय विदारणेन प्रशस्त पौरुषः यः अस्ति तस्य सः कः? प्रतापवान्। प्रतापः नाम तस्य नामोच्चारणेन एव, नामस्मरणेन एव, नामश्रवणेन एव यस्य भीतिः भवति, नाम तस्य शत्रोः भीतिः भवति, तादृशगुणयुक्तः। अतः श्रीरामस्य नामस्मरणेन श्रवणेन एव वैरिजनानां भीतिः भवति। तादृशप्रभावः अस्ति तस्य गुणस्य प्रभावः अस्ति। अतः तादृशः प्रतापवान्। अग्रिम गुणः अस्ति पीनवक्षाः। तत्र वक्षस्थले मांसलः अधिकः अस्ति, अतः मांसलवक्षाः, बृहत् वक्षाः इत्यर्थः। विशालाक्षः, तस्य नेत्रम् आयत लोचनः इति वदामः किल, तदेव विशाले अक्षिणी, यस्य अक्षिणी विशाले सः विशालाक्षः। पद्म पत्रायते विशाले अक्षिणी इत्यर्थः। तादृश विशाल नेत्रः लक्ष्मीवान्। लक्ष्मी इति शब्दस्य सौन्दर्यम् इति अर्थः, अतः सौन्दर्यवान् इत्यर्थः। अवयवेषु शोभायुक्तः इत्यर्थः। अनन्तरं साक्षात् सः नारायणः किल, सर्वथा लक्ष्म्या साकं भवत्येव, लक्ष्मीनारायणः सः, अतः लक्ष्मीवान्। यदा श्रीरामरूपेण अवतारं कृतवान् तत्र लक्ष्म्या साकम् अस्ति, नाम सीतारूप लक्ष्मीवान्, सीतया सहितः इत्यर्थः। लक्ष्मीवान् शुभलक्षणः, तस्य सकल लक्षण संपन्नः सः। एकैकस्य अवयवस्य स्वरूपं पश्यामः तत् शुभम् एव निवेदयति। शुभलक्षणः। दिव्यमङ्गलविग्रहवान् सः इति अत्र उक्तमस्ति। एवं समः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षाः विशालाक्षः लक्ष्मीवान् शुभलक्षणः इति एतस्मिन् श्लोके अष्टगुणाः, विशिष्टगुणाः नारद महर्षिणा उक्ताः। श्रीरामस्य विषयेपि साक्षात् महापुरुषस्य विष्णोः विषयेपि
उक्तः अस्ति, गुणाः उक्ताः सन्ति। अग्रिम श्लोके पूर्वं श्रीरामस्य अवयवलक्षणम्, आकृतिलक्षणम्, आकृतिविशेषः उक्तः अस्ति। इतः परं तस्य विभिन्नव्यावहारिकगुणाः उक्ताः सन्ति। यथा आदौ एव वाल्मीकिः पृष्टवान् धर्मज्ञः इति। धर्मज्ञः कः इति। इदानीं तदेव स एव शब्दः अत्र उल्लिखितः, धर्मज्ञः। धर्मं जानाति इति धर्मज्ञः सामान्यः अर्थः। धर्मं नाम अत्र शरणागतरक्षणरूपं धर्म। शरणागतवत्सलः सः, आपद्बान्धवः सः, अतः सः भक्तवत्सलः, शरणागतवत्सलः किं करोति? यः शरणागतिं प्राप्नोति तस्य रक्षणं करोति, तदेव तस्य धर्मः। अतः धर्मज्ञः, तं धर्मं सः जानाति इति। मित्रभावेन संप्राप्तं न त्यजेयं कथंचन, दोषो यद्यपि तस्य स्यात् सताम् एतत् अगर्हितम्। यः मित्रभावेन स्नेहभावेन समागतः भवति तस्य रक्षणं मम कार्यम्। अहं कथमपि न त्यजामि, कदापि न त्यजामि, यद्यपि तस्य दोषः स्यात् तथापि अगर्हितं, तस्य परिगणनं न करोमि, तस्य स्नेहभावमेव अहं परिगणयामि। अतः तं न त्यजामि, तं रक्षामि। अतः तादृशः धर्मशीलः धर्मज्ञः सः भक्तवत्सलः, भक्तरक्षणकर्ता, साक्षात् भगवान् अपि एवं श्रीरामः अपि। अग्रिम गुणः सत्यसन्धः। यस्य सन्धा, सन्धा नाम प्रतिज्ञा इत्यर्थः। यस्य सन्धा सत्या सः सत्यसन्धः। सत्या सन्धा यस्य सः सत्यसन्धः इति। सत्या नाम अमोघा, सर्वथा जयमेव ददाति, पराजयः इति नास्ति एव। अतः सत्या सन्धा, सत्य यस्य सः सत्यसन्धः। सहृदेव प्रपन्नाय तवास्मीति च याचते, अभयं सर्वभूतेभ्यः ददामि इति व्रतं मम। भगवान् श्रीरामः वदति, मम व्रतं। किं व्रतम्? अभयं ददामि, अभयप्रदानं करोति। कस्य कृते? सर्वेभ्यः भूतेभ्यः। यदा गजः आहूतवान् रक्ष इति प्रसिद्धपदमस्ति किल, आदिमूलमे इति, यदा आहूतवान् श्रीहरिं झटिति आगत्य तस्य रक्षणं कृतवान् किल। एवं मनुष्याणां, भक्तानां, सर्वजीवराशिनां, शरणागतानाम् अहं रक्षणं करोमि, तदेव मम व्रतं। तस्मात् अहं कदापि च्युतः न भवामि।
सकृतेव प्रपन्नाय एकवारं भवानेव मम शरणम् इति यदा आगच्छति तथा तस्य रक्षणं मम कार्यं मम धर्मः। तस्मात् सः न च्युतः भवति, सर्वथा तस्य रक्षणं करोति, तस्य गुणस्य सार्थकं करोति इति कारणेन सत्यसन्धः। अन्यः एकः श्लोकः अस्ति, साक्षात् श्रीरामः वदति, अप्यहं जीवितं जह्यां त्वां वा सीते सलक्ष्मणां न हि प्रतिज्ञां संश्रुत्य ब्राह्मणेभ्यो विशेषतः इति। कदाचित् हे सीते भवतीमहं त्यजामि अथवा मम जीवनमपि त्यजामि, किन्तु या प्रतिज्ञा मया कृता तां प्रतिज्ञां न त्यजामि इति श्री रामः साक्षात् वदति। अतः सीतायाः अपेक्षया, स्वकीय जीवनस्य अपेक्षया तस्य प्रतिज्ञा एव मुख्या इति ज्ञायते। तादृशः सत्यसन्धः। अतः एव रामस्य गुण विषये यदा वदामः, रामो द्विर्नाभिभाषते, द्विः न अभिभाषते। पूर्वम् एकवाक्यं वदति, ओ एवं न उक्तवान् किल इति न वदति। यद् वदति तदेव निरन्तरं वदति। तस्मात् सः च्युतः न भवति, पलायनं न करोति, तस्य वाक्यं सार्थकं सर्वदा करोति। अतः सत्यसन्धः। धर्मज्ञः शरणागतानाम् आश्रितानां रक्षणं मम धर्मः इति जानाति सः। तस्य क्रियान्वयनमेव अस्ति अग्रिम पदे। सत्यसन्धः निश्चयेन सः करोति, ग्यारंटी ददाति। अग्रे प्रजानां च हिते रतः। हितैषी अस्ति सर्वदा। प्रजानां नाम केवलं तस्य देशे अथवा तस्य शासनान्तर्गत भूमौ ये निवसन्ति तेषामेव इति न, सर्वेषां जनानां केवलम् इति न, प्राणिवर्गाणां सर्वेषां हिते रतः, हितकरणे तत्परः अस्ति, हितैषी अस्ति। तः धर्मज्ञः सत्यसन्धः हितैषी, प्रजानां हिते रतः, हितकरणे तत्परः। एवं सः करोति इति कारणेन यशस्वी, यशोवान्, कीर्तिमान् अस्ति। आश्रितानां रक्षणेन कीर्तिः। कथं यशस्वी, कथं कीर्तिः इत्युक्ते, ये रक्षिताः, श्रीरामेण रक्षिताः, भगवता श्रीमन्नारायणेन रक्षिताः, ते सर्वे वदन्ति किल, सः एव मम रक्षणं कृतवान्, स एव मम रक्षणं कृतवान् इति आश्रिताः वदन्ति किल। तद्वारा तस्य कीर्तिः। यशस्वी ज्ञानसम्पन्नः, ज्ञानसम्पन्नः नाम ज्ञानवान् इति सामान्यः अर्थः। अत्र ज्ञानं किं सूचयति इत्यचेत्, एकं
मनुष्यं पश्यति अथवा प्राणिनं पश्यति तदा तस्य स्वरूपेण एव अवस्थां ज्ञातुम् इच्छति, जानाति। ओ सः दुरवस्थायाम् अस्ति इति ज्ञात्वा तस्य साहाय्यं करोति। हितैषी किल, तस्य साहाय्यं करोति स्वरूपतः स्वभावतः च। अथवा एकस्य स्वभावं पश्यति, कस्यचित् स्वभावं दृष्ट्वा स्वभावः एवम् अस्ति, तत्र एवं मया साहाय्यः करणीयः इति ज्ञात्वा साहाय्यं करोति। अतः स्वरूपतः स्वभावतः च सर्वविषयज्ञशीलः अस्ति श्रीरामः, भगवान् श्रीमन्नारायणः अपि ज्ञानसम्पन्नः। अन्यः ज्ञानं यदा साक्षात् श्रीमन्नारायणस्य विषये वदामः, परमपुरुषस्य विषये वदामः, सः ब्रह्मज्ञानी अस्ति किल, ब्रह्मज्ञानपरिपूर्णः सः, ज्ञानस्वरूपी अस्ति सः। जटायुषं प्रति उक्तवान् एवं, मया त्वं समनुज्ञातः गच्छ लोकान् अनुत्तमान्, अनुत्तमान् लोकान् गच्छ इति। नाम मोक्षलोकम् अत्यन्तम् उन्नतं स्थानमस्ति, तत् स्थानं भवान् गच्छ इति। केन एतादृशम् आज्ञां दातुं शक्यते? केन शक्यते? ब्रह्मज्ञानी एव शक्नोति। मया त्वं समनुज्ञातः, अहमेव अनुज्ञां ददामि, आज्ञां ददामि, भवान् मोक्षलोकं गच्छ इति। अतः ब्रह्मत्वं ब्रह्मज्ञानं प्राप्नुयात्। कः तादृशं निर्देशं कर्तुं शक्नोति? ब्रह्मज्ञानी एव। किन्तु सः तस्मिन् सन्दर्भे मनुष्यरूपेण अस्ति। आत्मानं मानुषं मन्ये रामं दशरथात्मजम्। अहं दशरथस्य पुत्रः इति एतस्मिन् अवतारे अस्मि, तथापि मम मूलशक्तिः अस्ति, मूलस्वरूपम् अस्ति परमात्मस्वरूपम्। अतः भवान् उन्नतस्थानं गच्छ इति जटायुषं प्रति वदति। सः ब्रह्मज्ञानी अस्ति इति अर्थः। अतः ज्ञानसम्पन्नः। अग्रिम गुणः अस्ति शुचिः, परिशुद्धः, पावनः अस्ति। तस्य ऋजुत्वं विद्यते। तत्र आभ्यन्तर शुचिः, बाह्य शुचिः द्वयं। बाह्याभ्यन्तर शुचियुक्तः इत्यर्थः। तादृशः शुचिः। विभिन्न दोषगुणाः यदि भवन्ति शुचित्वं न भवति, किन्तु सः सर्व सद्गुण संपन्नः अस्ति। अतः अंतरंगे अपि शुचिः अस्ति, शुचित्वम् अस्ति, सः शुचिः अस्ति। अनन्तरं बाह्येपि व्यवहारेषु अपि सः शुचिः एव। अतः बाह्य आभ्यन्तर शुद्धियुक्तः शुचिः। समाधिमान्, तत्पूर्वम् अस्ति शुचिः वश्यः इति। वशङ्गतः, जितेन्द्रियः इति।
शुचिः इति उक्त्वा अनन्तरं वश्यः इति। सामान्य मनुष्याः अपि वश्यः, मनुष्यः वश्यः, किन्तु इन्द्रियाणां वशङ्गतः। किन्तु एषः शुचिः अस्ति, इन्द्रिय निग्रहणं कृतवान् अस्ति, इन्द्रियाणि तस्य वशङ्गतानि, वश्यः इत्यर्थः। अन्यः अर्थः अस्ति पितृ आचार्यादि विनीतः इत्यर्थः। यदा दशरथः काननं गच्छ इति वदति तस्य वाक्यपरिपालनं करोत्येव। तत्पूर्वं भवान् युवराजः अस्ति, भवान् महाराजः भवतु, भवतः पट्टाभिषेकः अस्ति इति वदति, तस्य वाक्यमपि शृणोति, पितृवाक्यपरिपालनं करोति सः। तादृशः विनीतसम्पन्नः। न केवलं पितुः इति न, सर्वेषां ज्येष्ठानामपि सः, आचार्याणामपि सः तेषां वाक्यं श्रुत्वा तदनुसृत्य सः परिपालयति, वाक्यपरिपालनं करोति। अतः अवश्यः केन शक्यते? जितेन्द्रियेण एव एवं शक्यते। जितेन्द्रियः अग्रिमम्, एवं जितेन्द्रियः भवति, तस्य फलं किम्? समाधिमान्। योगशास्त्रे समाधिः इति एका, समाधिः इति स्थितिः उक्ता, अत्यन्त उन्नतस्थितिः। वयं रामकृष्ण परमहंसादीनां विषये पठितवन्तः स्युः, सः समाधि स्थितिं प्राप्तवान् इति। नाम यदा जीवनं करोति, जीवति, तदा तस्य शरीरं सर्वं विस्मृत्य तस्य जीवः लयं प्राप्नोति, प्रकृत्या लयं प्राप्नोति। तादृशः समाधिमान्। समाधि नाम अत्र अन्यः आश्रित रक्षण चिंता। सर्वथा यदा श्रीरामः अवतारं, श्रीरामरूपेण अवतारं कृतवान्, तस्य चिन्तनं कुत्र आसीत्? आश्रितानां जनानां रक्षणे आसीत्। अतः आश्रित रक्षण चिंता तदेव समाधिः। भक्तवत्सलः आश्रित रक्षणः, योगी अपि अस्ति, सज्जनानाम् आश्रित जनानां रक्षणकर्ता अपि अस्ति। अतः समाधिमान्। एवं धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान् इति विशिष्टगुणाः वर्णिताः, उल्लिखिताः। एते गुणाः भगवतः श्रीरामस्यापि, अवतारपुरुषस्य श्रीरामस्यापि अन्वयं, गुणाः अन्वयं प्राप्नुवन्ति। एवं साक्षात् परमात्म स्वरूपी अस्ति श्रीमन्नारायणः, तस्य अपि एते गुणाः अन्विताः भवन्ति इत्युक्त्वा अविष्टान् अंशान् अग्रिमवर्गेषु परिशीलयामः इत्युक्त्वा विरमामि। श्रीरामाय नमः। इतोपि एकश्लोकमपि
अग्रिम श्लोके अस्ति अग्रिमगुणः तत्र सत्यसन्धः समाधिमान् इत्यादिकं वयम् उक्तवन्तः किल। तत्र वयं बहूनां जीवनचरित्रं पश्यामः, अवतारगुणेषु वयं पश्यामः। तत्र एते सर्वे गुणाः अन्विताः भवन्त्येव। यदा प्रह्लादः प्रार्थनां कृतवान् तदा तन्निमित्तं स्तम्भात् तस्य स्वरूपं प्रदर्शितवान्। अतः कथञ्चित् अहं भक्तस्य संरक्षणं करोमि, मम वाक्यपरिपालनं करोमि, अहं सत्यसन्धः अस्मि, समाधिमान् अस्मि इति सर्वथा भक्तस्य भक्तजनस्य रक्षणे चिन्तायुक्तः अस्ति इति दृष्टवन्तः। इदानीं प्रजापतिसमः अग्रिमम् अस्ति। प्रजापतितुल्यः जगद्रक्षणे प्रजापतितुल्यः। यद्यपि इदानीं श्रीरामरूपेण दशरथस्य पुत्ररूपेण जन्म प्राप्तवान्, मनुष्यरूपेण भूलोकम् आगतवान्, तथापि प्रजापतिसमः मनुष्यरूपेपि सनातन विभूति संपन्नः सः। भूलोकम् आगतवान् तथापि तस्य न्यूनत्वं नास्ति। पूर्ववत् सः प्रजापतिसमः श्रीमान्। श्रीमान् लक्ष्म्या, श्रीः नाम लक्ष्मीः, लक्ष्म्या सहितः, अतः श्रीमान्। श्रीरामावतारे सीतया सहितः इत्यर्थः। दिव्यस्वरूपी श्रीः नाम सौन्दर्यम् इत्यपि अर्थः। दिव्यस्वरूपी अनन्तरम् अखण्डित ऐश्वर्य संपन्नः, सर्वविध ऐश्वर्य संपन्नः सः श्रीमान्। धाता एतेन गुणेन सः किं करोति? सर्वेषां परिपोषणं करोति। परिपोषकः, धाता नाम परिपोषकः। कदाचित् दुष्टाः अपि आगच्छन्ति एव किल। यदि आगच्छन्ति तदा सः किं करोति? रिपुनिषूदनः, रिपुनिषूदनः रिपून् शत्रून् निषूदयति, निरस्यति, नाशयति, दूरीकरोति। भगवद्गीतायां भगवता एव प्रोक्तम्, अहं पौनःपुण्येन अवतारं स्वीकरोमि। किं निमित्तं? परित्राणाय साधूनां विनाशाय च दुष्कृताम्। अतः साधुजन संरक्षणं, दुष्टजनात् साधुजन संरक्षणम्। अतः शिष्टानां परिरक्षणं, परिपालनं, दुष्टानां निवर्तनं, दूरीकरणमपि तस्य धर्मः। अतः रिपुनिषूदनः रिपूणां नाशनं कृतवान्। रक्षिता तेन रक्षिता जीवलोकस्य
धर्मस्य परिरक्षिता। रक्षिता जीवलोकस्य रक्षिता। जीवलोके यदि बहिस्तात् कष्टम् आगच्छति, दुष्टात् यदा कष्टम् आगच्छति दुष्टनिग्रहणं कृत्वा रक्षणं करोति, प्रजानां रक्षणं करोति, भूलोके सर्वेषां रक्षणं करोति। अतः जीवलोकस्य रक्षिता, रक्षणकर्ता। अनन्तरं जीवलोकस्य धर्मस्य परिरक्षिता। धर्मस्य परिरक्षिता। तस्य धर्मः कः? रक्षणमेव तस्य धर्मः। क्षत्रिय शब्दस्य अर्थः कः? क्षतात् त्रायत इति। क्षत्रस्य शब्दः भुवनेषु रूढः इति कालिदासः वदति। कष्टे सन्ति, कष्टपरिस्थितौ ये सन्ति, तेषां रक्षणं मम धर्मः इति। अतः तस्य रक्षणं करोति। अतः जीवलोके ये सन्ति, ये जनाः सन्ति, ये प्राणिवर्गाः सन्ति, सर्वेषां रक्षणं करोति। तदेव तस्य धर्मः, तस्य धर्म परिपालनं करोति। एवं सः धर्मस्य, स्वकीय धर्मस्य रक्षणं, रक्षणम् एव मम धर्मः, तस्य धर्मस्य रक्षणमपि करोमि इति करोति। अतः धर्मस्य परिरक्षिता अस्ति। तादृशः गुणवान् रक्षणकर्ता अस्ति। सः अस्मान् अपि रक्षति इति उक्त्वा तस्य चरणारविन्दे मदीय नमस्कारान् समर्पयामि। धन्यवादाः महोदय। अधुना वयं रामभजनं शृणुमः। ततः पूर्वम् एका सूचना अस्ति। एषः वर्गः प्रति बुधवासरं 6:30 भवति प्रातःकाले। सर्वे अपि शृण्वन्तु, लाभान्विताः भवन्तु, अन्यान् अपि सूचयन्तु। सरलसंस्कृतेन एतादृशवर्गाः विरलाः भवन्ति। अतः अन्यान् अपि ये प्राथमिकस्तरे पठन्ति, ये किञ्चित् संस्कृतम् अवगच्छन्ति, शिबिरप्रविष्टाः सर्वे अपि एतद् अवगन्तुं शक्नुवन्ति। ये संस्कृत अध्ययनं कुर्वन्ति ते अपि पदानां गभीर अर्थान् ज्ञातुं शक्नुवन्ति। अतः अवश्यं शृणुमः, अन्यान् अपि श्रावयामः। इदानीं रामभजनं शृणुमः। तदर्थमहं उमामहेश्वरी भगिनीम् आह्वयामि। भजनेन वर्गस्य समाप्तिः भवति। नमः सर्वेभ्यः। दाशरथे राम जय जय राम, रघुकुलभूषण राजा राम। दाशरथे राम जय जय राम, रघुकुलभूषण राजा राम। सीता वल्लभ कोदंड राम, सीता वल्लभ कोदंड राम। कल्याण गुण राम श्री रघुराम, कल्याण गुण राम श्री रघुराम। दाशरथे राम जय जय राम, रघुकुलभूषण राजा राम। कौसल्यासुत कोदंड राम, कौसल्या सुत कोदंड राम
कल्याण गुण राम श्री रघुराम कल्याण गुण राम श्री रघुराम दाशरथ राम जय जय राम रघुकुल भूषण राजा राम रघुकुल भूषण राजा राम रघुकुल भूषण राजा राम। धन्यवादः। पुनर्मिलामः।